शाय च नमः श्रमाय च प्रतिश्रमाय च नम आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्नते च नमो धर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृजाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णेषुवेनायुधे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पच्छाय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रियाय च तप्याय च नमो वात्याय च रेष्मियाय च नमो वास्तव्याय च वास्तुराय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च कूर्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः शिष्प्याय च धेन्याय च नमः शिखज्याय च प्रवाह्याय च नमः हिरण्याय च प्रवत्स्याय च नमः क्रिगंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमः स्वल्प्याय च गेह्याय च नमः कार्याय च गह्वरेष्ठाय च नमो आर्तदय्याय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लभ्याय च नमः ऊर्व्याय च शून्याय च नमः पन्याय च वन्नसज्जाय च नमः परमाणाय चाभिघ्नते च नमः आख्यितते च प्रक्षितते च नमो वह्निरेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजह्नत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवर्गेभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माहेर्मा रोमो येषाम् किञ्चना मम याते रुद्र शिवा तनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नामृतजीवसे इमागुम् रुद्राय तपसे कभर्जिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पृष्टम् ग्रामे अस्मिन्ननातुरम् मृणाना रुद्रोतनामयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुरायये भिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकम् मानमुक्षन्तमुतमानमुक्षितम् मानोभिः पितरम् मोतमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु वीरिषः वीरान्मानो रुद्रभामिनोऽवधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नभस्मेते अस्तु रक्षा च नो अधिजदेव ब्रूह्यथा च नः शर्म यच्छद्विबर्हाः स्तुहि श्रुतम् गर्तसदम् युवानम् मृगन्न भीममुपहत्तुमुग्रम् मृडाजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्त्वपरिद्वेषस्य दुर्मतिरघायोः अवस्थिरामघवध्यस्तनुष्वमेढ्वस्तोकायतनयाय मृडय मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्तिम् वसान आजरपिनाकम् बिभ्रतागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निवपन्तु ताः। सहस्राणि सहस्रधा बाहुवस्तव हेतयः। तासामीशानो भगवः पराचीनामुखाकृधि। सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषागम् सहस्रयोजने वधन्वानि तन्मसि। अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवास्य दिगण्ठाः सर्वा अधः क्षमाचराः। नीलग्रीवास्य दिगण्ठादिवगम् रुद्रा उपश्रिताः। ये वृक्षेषु सस्पिञ्जरा नील।